नमस्ते विद्यार्थिन्। आज वयं शब्दस्य विषये जाने स्मः। आद् का शब्दः रामशब्दः। आकारान्तः पुल्लिङ्गः रामशब्दः। प्रथमा विभक्ति रामः रामौ रामाः। द्वितीया विभक्ति रामं रामौ रामान्। तृतीया विभक्ति रामेण रामाभ्यां रामैः। चतुर्थी विभक्ति रामाय रामाभ्यां रामेभ्यः। पञ्चमी विभक्ति रामात् रामाभ्यां रामेभ्यः। षष्ठी विभक्ति रामस्य रामयोः रामाणां। सप्तमी विभक्ति रामे रामयोः रामेषु। सम्बोधन प्रथमा हे राम हे रामौ हे रामाः। You see that द्वितीया prathama and dvitiya vibhakti dvivachanam are same. Chaturthi panchami bahuvachanam are same. Tritiya chaturthi panchami dvivachanam are same. Panchami saptami dvivachanam shashti saptami dvivachanam are same. You see it. This is very important for you. धन्यवादः।